श्रीदुर्गा सप्तशती दशमोऽध्यायः। ध्यानम्। ॐ उत्तप्तहेमरुचिरां रविचन्द्रवह्नि। ॐ उत्तप्तहेमरुचिरां रविचन्द्रवह्नि। नेत्रां धनुःसरयुताङ्कुशपाशशूलम्। नेत्रां धनुःसरयुतां कुशपाशशूलम्। रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपाम्। रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपाम्। कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ॐ नमः चण्डिकायै। ॐ नमः चण्डिकायै। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं। निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितम्। हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः। हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः। बलाबले पादुष्टे त्वं मा दुर्गे गर्वमावह। बलाबले पादुष्टे त्वं मा दुर्गे गर्वमावह। अन्यासां बलमाश्रित्य युध्यसे याति मानिनी। अन्यासां बलमाश्रित्य युध्यसे याति मानिनी। देव्य उवाच। देव्य उवाच। एकैवाहं जगत्यत्र द्वितीया काममापरा। एकैवाहं जगत्यत्र द्वितीया काममापरा। पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः। पश्येता दुष्टमय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम्। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम्। तस्या देव्यास्तनौ जग्मुरेकैवासीत् तदाम्बिका। तस्या देव्यास्तनौ जग्मुरेकैवासीत् तदाम्बिका। देव्य उवाच। देव्य उवाच। अहं विभूत्या बहुभिः रूपैर्यदा स्थिता। अहं विभूत्या बहुभिः रूपैर्यदा स्थिता। तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच। ऋषिरुवाच। ततः प्रववृते युद्धं देव्याः शुम्भस्य चोभयो। ततः प्रववृते युद्धं देव्याः शुम्भस्य चोभयो। पश्यतां सर्वदेवानामसुराणां च दारुणम्। पश्यतां सर्वदेवानाम् असुराणां च दारुणम्। सर्वर्षैः सितैः शस्त्रैस्तथा अस्त्रैश्चैव दारुणैः। सर्वर्षैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः। तयोर्युद्धमभूद् भूयः सर्वलोकभयङ्करम्। तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका। दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका। बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः। भञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः। मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी। मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी। बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः। भवञ्जलीलयोग्रहुङ्कारोच्चारणादिभिः। ततः सरसतैर्देवीमाच्छादयतसोऽसुरः। ततः सरसतैर्देवीमाच्छादयतसोऽसुरः। सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः। सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः। छिन्ने धनुषु दैत्येन्द्रस्तथा शक्तिमथा ददे। छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे। चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमत्। ततः खड्गमुपादाय शतचन्द्रं च भानुमत्। अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः। अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः।
नामधिपेश्वरः तस्यापतत एवासु खड्गं चिच्छेद चण्डिका तस्यापतदेवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः सितैर्बाणैश्चर्मचार्ककरामलम् धनुर्मुक्तैश्चर्मचार्करामलम् हताश्वः स तदा दैत्यश्छिन्न धन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः सरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रग्रह्योर्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमं सिद्धा मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सचिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गतासुः पपातोर्भ्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथिवीं साब्धिद्वीपां सपर्वताम् ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं च भवन्नभः उत्पातमेघाः शोलकाये प्रागा संस्थे समं ययुः सरितो मार्गवाहिन्यस्तथास्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसा बभूवुर्निहते तस्मिन् गन्धर्वाललितं जगुः अवादयस्तथैवान्ये नृतुश्चाप्सरो गणाः बभुः पुण्यास्तथा वाताः सुप्रोभो भूद्दिवाकरः जज्ज्वलुश्चाग्नयः शान्ता शान्ता दिग्जनितस्वनाः ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये शुम्भवधो नाम 10मोऽध्यायः। श्रीजगदम्बार्पणमस्तु।